ஸ்ரீ குருபியோ நம்ம அனைவருக்கும் நமஸ்காரம் இன்று ஏகாதசி நாளை வரலட்சுமி நோன்பு மற்றும் அடுத்த விஷ்ணுபதி புண்ணிய கால தினம் இந்த மூன்று நாளும் சொல்வதற்கேற்ப ஒரு ஸ்தோத்திரம் பார்க்கலாம் ஏகாதசி திதி மகாவிஷ்ணுவிற்கு உகந்தது அன்று ஒருவர் செய்யும் பூஜைகள் ரத்த அனுஷ்டானங்கள் ஸ்தோத்திர பாராயணங்கள் மிகச்சிறந்த பலன் தரும் என்பது ஐதீகம் இந்த ஏகாதசியை விடவும் ஆயிரம் மடங்கு அதிக பலன் தரக்கூடியது விஷ்ணுபதி புண்ணிய காலம் இந்த தினத்தில் மகாவிஷ்ணுவின் அருளும் கருணையும் மிக மிக அதிகமாக பரிபூரணமாக கிடைக்கும் அரிதான நாள் இது அடுத்து வரங்களை அள்ளி தரும் வரமகாலுமி விரதம் இந்த மூன்று நாட்களும் அல்லது மூன்று நாட்களில் ஒரு நாளாவது சொல்லலாம் அதற்கேற்ப அதர்வ ரகசியத்தில் பார்கவ ரிஷி அருளிய ரகசியத்தில் ரகசியமான அற்புத பலன்களை அள்ளித்தரவல்ல ஸ்ரீ நாராயண ஹிருதயம் மற்றும் ஸ்ரீ லட்சுமி ஹிருதயம் பாராயணம் செய்யலாம் இதை பாராயணம் செய்து மகா தரித்திரன் கூட பெரும் தனவானாகிறான் தொடர்ந்து இதை பாராயணம் செய்து வர கஷ்டங்கள் காணாமல் போகும் வறுமை அடியோடு ஒழியும் சந்தேகம் இல்லாமல் செல்வ செழிப்பும் மகிழ்ச்சியும் நிலைத்திருக்கும் இந்த தினத்தில் சொல்ல ஆயிரம் மடங்கு பலன் அதிகம் இரண்டு சேர்த்துதான் பாராயணம் செய்ய வேண்டும் இதை ஜப்பித்து வந்து முன்னோர்கள் சகல சௌபாகியங்களும் பெற்று தலைமுறை தலைமுறையாக ஸ்ரீ லட்சுமி கட்டாட்சமும் நீண்ட ஆயுள் ஆரோக்கியம் அமைதியும் மகிழ்ச்சியும் பெற்று வாழ்ந்து வந்தன தினமும் சொல்ல முடியாவிட்டாலும் வெள்ளிக்கிழமையிலும் முக்கிய நாட்களில் பண்டிகை தினங்களில்

ध्यानम् दित्य सङ्काशं पीतवासं चतुर्भुजम् शङ्खचक्र गदापाणिं ध्यायेल्लक्ष्मीपतिं हरिं त्रैलोक्याधार चक्रं तदुपरि कमटं तत्र चानन्द तन्मध्ये भूमि पद्माङ्कुश शिखर दलं कर्णिकाभूतमेरुं तत्रस्थं शान्तमूर्तिं मणिमयमकुटं सन्ततं चिन्तयामि ओम् नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो दाता नारायणः परः नारायणः परो दाता नारायण नमोऽस्तु ते नारायणः परं दाम ध्यानं नारायणः परः नारायणपरो धर्मो नारायण नमोस्तु ते नारायणः परो वेद्यः विद्यानारायणः परः विश्वं नारायणः साक्षान्नारायण नमोऽस्तु ते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते रविर्नारायणस्तेजश्चन्द्रो नारायणो मघः वह्निर्नारायणः साक्षान्नारायण नमोऽस्तु ते नारायण उपास्य स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः पलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणशुद्धो नारायण नमोऽस्तु ते नारायण दहराज्ञे हृदि स्थितः प्रेरकः प्रे त्वया प्रेरितमानसः त्वदाज्ञां जपामि शिरसाधृत्वा जपामिपासनर्थकृद्भवातीतो भव सौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदिष्टान् मात्रेण सा वै सर्वार्थकारिणी त्वमेतां च सर्व कामान् प्रदर्शय न मे त्वदन्यस्रातास्ति त्वदन्यन्न हि दैवतम् त्वदन्यन्न हि जानामि पालकम् पुण्यवर्दनम् यावत् सांसारिको भावो मनस्तो भावनात्मकः तावत्सिद्धिर्भवेत् साध्या सर्वता सर्वदा विभो पापिनामकमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये त्वयाहं नैव सृष्टश्चेन्न स्यात् दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृतोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृत् त्वदन्यः कोऽत्र जगतीतले त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखात्वमेव त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देव देव प्रार्थना दशकं चैव मूलाष्टकमतः परं यः पटे शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेतद्विना कृतम् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीकृद्यति सर्वदा एतत् सङ्कलितं सर्वकामफलप्रदं सर्वकामफलप्रदम् लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्य सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रम् जपे नारायणं पुनर्नारायणं पुनर पुनर्लक्ष्मीनुतिम् जपेत् पुनर्नारायणम् जाप्यं सङ्कलीकरणम् भवेत् एवम् मध्ये द्विवारेण जपेत् सङ्कलितम् तु तत् लक्ष्मीहृदयकम् स्तोत्रं सर्वकामप्रकाशितं तद्वत् जपादिकम् कुर्यादेतत् सङ्कलितम् शुभम् सर्वान् कामान् अवाप्नोति आदिव्याधिभयम् हरेत् गोप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपये साधये सुदी यत्रैतत् पुस्तकम् भूतपैशाच भूतपैशा च नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधये भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयम् सर्वता सर्वदा सत्यं गोपयेत् साधयेत् सुदे गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः इति अथर्वरहस्ये उत्तरभागे नारायणहृदयम् सम्पूर्णम् श्रीलक्ष्मीहृदयस्तोत्रम् अस्य श्रीमहालक्ष्मीहृदयस्तोत्रमहामन्त्रस्य भार्गवर्षिः अनुष्टुपादीनि नाणाचन्दांसि आद्यादि श्रीमहालक्ष्मीर्देवता बीजं श्रीम ह्रीं शक्तिः अङ्कीलकम् आद्यादिमहालक्ष्मीप्रसादसिद्ध्यर्थम् जपे विनियोगक ध्यानम् हस्तद्वयेन कमले धारयन्तीं स्वलीलया हारनूपुरसंयुक्तां लक्ष्मीं देवीं विचिन्तये कौशेयपीतवसनामरविन्दनेत्रां पद्मद्वयाभयवरोध्यत पद्महस्ताम् उद्यच्च तार्कसदृशीं परमाङ्कसंस्तां जनित्रीम् पीतवस्त्रां सुवर्णाङ्गीं पद्महस्तद्वायान्विताम् लक्ष्मीं ध्यात्वेति मन्त्रेण स भवेत् पृथिवीपतिः मातुलुङ्गं गदां केटं पाणौ पात्रं च नागं लिङ्गं च योनिं च बिभ्रतीं चैव मूर्धनि वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बूनदाभां तेजोरूपां कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं ददानाम् आद्यां शक्तिं सकलजननीं विष्णुवामाङ्कसंस्ताम् श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्तिसाधनैकसुखावखं स्मरामि नित्यं देवेशि त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा भजामि परमेश्वरीम् यं समस्त सौभाग्यकरी महाश्रियं समस्तकल्याणकरीं महाश्रियं भजाम्यहं ज्ञानकरीं महाश्रियं विज्ञानसम्पत् सुखदां सनातनीं विचित्र मनोहराम् खप्रदायिनीं नमाम्यखं भूतिकरीं हरिप्रियां समस्तभूतान्तरसंस्थिता त्वं समस्तभोक्त्रीश्वरि विश्वरूपे तन्नास्ति यत्तवद्वयतिरिक्तवस्तु त्वत्पादपद्मं प्रणमाम्यहं श्री दारिद्र्यदुःखौ गतमोपहन्त्री त्वत्पादपद्मम् मयि सन्निधत्स्व दीनार्तिविच्छेदनहेतुभूतैः कृपाकटाक्षैरभिषिञ्चम् मा श्री अम्ब प्रसीद दृष्ट्या मां त्वत्कृपाद्रविनगेहमिमं कुरुष्व आलोकय प्रणतहृद्गतशोकहन्त्रि त्वत्पादपद्मयुगलं प्रणमाम्यघं श्री क्षान्त्यै नमोऽस्तु शरणागतरक्षणायै कान्त्यै नमोऽस्तु कमणीय क्षान्त्यै नमोऽस्तु दुरितक्षयकारणायै दात्रै नमोस्तु धनधान्यसमृद्धिदायै शत्यै नमोस्तु शशिशेखरसंस्तुतायै रत्यै नमोस्तु रजनीकरसोदरायै भक्त्यै नमोस्तु भवसागरतारकायै मत्यै नमोस्तु मधुसूदनवल्लभायै लक्ष्म्यै नमोस्तु शुभलक्षणलक्षितायै सिद्धै नमोस्तु शिवसिद्धसुपूजितायै धृत्यै नमोस्त्वमितदुर्गतिभञ्जनायै गत्यै नमोस्तु वरसद्गतिदायिकायै देव्यै नमोस्तु दिवि देवगणार्चितायै भूत्यै नमोस्तु भुवनार्तिविनाशनायै धात्रै नमोस्तु धरणीधरवल्लभायै दर पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै सुतीव्रदारिद्र्यविदुःखन्त्रै नमोऽस्तु ते सर्वभयापहन्त्रै श्रीविष्णुवक्षस्थलसंस्थितायै नमो नमः सर्वविभूतितायै जयतु जयतु लक्ष्मी लक्षणालङ्कृताङ्गी जयतु जयतु पद्मा पद्म जयतु जयतु विद्या विष्णुवामाङ्खसंस्था जयतु जयतु सम्यक् सर्वसम्पत्करी श्री जयतु जयतु देवी देवसङ्गाभिपूज्य जयतु जयतु भद्रा भार्गवी भाग्यरूपा जयतु जयतु नित्या निर्मलज्ञानवेद्या जयतु जयतु सत्या सर्वभूतान्तरस्ता जयतु जयतु रम्या रत्नगर्भान्तरस्ता जयतु जयतु शुद्धा शुद्धजाम्बूनदाभा जयतु जयतु कान्ता कान्तिमद्भासिताङ्गी जयतु जयतु सुशान्ता शीघ्रमागच्छ सौम्ये यस्या कलाया कमलोद्भवाद्या रुद्राश्च शक्रप्रमुखाश्च देवा जीवन्ति सर्वेपि सशक्तयस्ति प्रभुत्वमाप्ता परमायुषस्ते लिलेकनिटिले विधिर्म लिपिं विसृज्यान्तरम् त्वया विलिखितव्यमेतदिति तत् प्तये तदन्तरफले स्फुटं कमलवासिनी श्रीरिमाम् समर्पय समुद्रिकां सकलभाग्यसंसूचिकां कलय ते यथा देवि जीवन्ति सचराचरा तथा सम्पत्करे लक्ष्मि सर्वदा सम्प्रसीद मे यथा विष्णुर्ध्रुवे नित्यं स्वकलां सन्न्यवेशयत् तथैव स्वकलां लक्ष्मी मयि सम्यक् समर्पय सर्वसौख्यप्रदेविक्तानामभयप्रदे अचलां कुरु यत्नेन कलां मयि निवेशितां मुदास्तां मत्पाले परमपदलक्ष्मीस्फुटकला सदा वैकुण्ठश्रीर्निवसतु कला मे नयनयोः वसेत् सत्ये लोके मम वचसि लक्ष्मीर्वरकला श्रियश्वे निवसतु कला मे स्वकरयोः तावन्नित्यं ममाङ्गेषु क्षीराब्दौ श्रीकलावसेत् सूर्याचन्द्रमसौ यावद्यावल्लक्ष्मीपति सर्वमङ्गलसम्पूर्णा सर्वैश्वर्यसमन्विता आद्यादि त्वत्कलामयि तिष्ठतु अज्ञानतिमिरं हन्तुं शुद्धज्ञानप्रकाशिका सर्वैश्वर्यप्रदामेस्तु त्वत्कलामयि संस्थिता अलक्ष्मीं हरतु क्षिप्रं तमः सूर्यप्रभायता वितनोतु मम श्रेयस्त्वत्कलामयि संस्थिता ऐश्वर्यमङ्गलोत्पत् निदीयते मयि तस्मात् कृतार्थोऽस्मि पात्रमस्मि स्थितेस्तव भवदावेश भाग्यार्हो भाग्यवानस्मि भार्गवी त्वत्प्रसादात् पवित्रोऽहं लोकमातर्नमोऽस्तु ते पुनासि मां त्वत्कलयैव यस्मात् अतः समागच्छ ममाग्रतस्त्वं परं पदं श्रीर्भव सुप्रसन्ना मय्यच्युतेन प्रविशादि लक्ष्मीः श्रीवैकुण्ठस्थिते लक्ष्मीसमागच्छ ममाग्रतः नारायणेन सखमां कृपा दृष्ट्यावलोकय सत्यलोकस्थिते लक्ष्मि त्वं ममागच्छ सन्निधिं वासुदेवेन सखिता वरदा भव श्वेतद्वीपस्थिते शीघ्रमागच्छ सुव्रते विष्णुना सखिते देवी जगन्मातु प्रसीद मे क्षीराम्बुदिस्थिते लक्ष्मी समागच्छ समाधवा त्वत्कृपादृष्टिसुदया सततं मां विलोकय रत्नगर्भस्थिते लक्ष्मी परिपूर्णे हिरण्मये स्थित्वा शुपुरतो मम स्थिरा भव महालक्ष्मी निश्चला भव निर्मले प्रसन्ने कमले देवी प्रसन्नहृदया भव श्रीधरे श्रीमहाभूते न्तस्तं महानिधिं शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय श्री वसुदे श्रीवसुदेव वसुध्रीकृपामये त्वत्कुक्षिगत सर्वस्वं शीघ्रं मे सम्प्रदर्शय विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वद्गर्भगत हेमादीन् सम्प्रदर्शय दर्शय रसातलगते लक्ष्मी शीघ्रमागच्छ मे पुरः जाने परमं रूपं मातर्मे सम्प्रदर्शय आविर्भवमनो वेगा शीघ्रमागच्छ मे पुरः मा वत्स वैरिहेक्त्वा कामं गौरिवरक्ष माम् देवि शीघ्रं समागच्छ धरणि गर्भसंस्थिते मातस्त्वद्भृत्य भृत्योखं मृगये त्वां कुतूहलात् उत्तिष्ठ जागृहि मे समुत्तिष्ठ सुजागृहि अक्षयान् लशान् सुवर्णेण सुपूरितान् निक्षेपान् मे समाकृष्य समुद्धृत्य ममाग्रतः समुन्नता भूत्वा समादेहि धरान्तरात् मत्सन्निधिम् समागच्छ मदाखितकृपारसात् प्रसीद श्रेयसाम् दोग्री लक्ष्मीर्मिनयनाग्रतः अत्रोपविश लक्ष्मित्वम् स्थिरा भव किरण्मये सुस्थिरा भव सम्प्रीत्या प्रसीदवरदा भव आनीतां स्तुतता देवी निदीन्मे सम्प्रदर्शय अध्यक्षणेन सहसा दत्त्वा संरक्ष मां सदा मयि तिष्ठततानित्यं यतेन्द्रादिषु तिष्ठसि अभयं कुरु मे देवी महालक्ष्मीर्नमोऽस्तु ते समागच्छ महालक्ष्मी शुद्धजाम्बूनदप्रभे प्रसीद पुरतस्ति तं मां विलोकय लक्ष्मीर्भुवम् गताभासि यत्र यत्र किरण्मयी तत्र तत्र स्थिता त्वम् मे तव रूपम् प्रदर्शय क्रीडन्ति बहुधा भूमौ परिपूर्णकृपामयि मम मूर्दणिते हस्तम् अविलम्बितमर्पय फलद्भाग्योदये लक्ष्मी समस्तपुरवासिनी प्रसीद मे महालक्ष्मि परिपूर्णमनोरथे अयोध्यादिषु सर्वेषु नगरेषु समास्थिते वैभवैर्विविधैर्युक्तै समागच्च मुदान्विते समागच्छ समागच्च ममाग्रे भव सुस्थिरा करुणारसनिष्यन्दनेत्रद्वयविलासिनि सन्निधस्त्वमहालक्ष्मि त्वत्पाणिं मम मस्तके करुणासुदया माम् त्वम् अभिषिञ्च्य स्थिरं कुरु सर्वराजगृहे लक्ष्मी समागच्छ बलान्विते स्थित्वा शुपुरतो पुरतो मेद्य प्रसादेन भयं कुरु सादरं मस्तके हस्तं मम त्वं कृपयार्पय सर्वराजगृहे लक्ष्मी त्वत्कला मयि तिष्ठतु आद्यादि श्रीमहालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं प्रसीद मे महालक्ष्मी सुप्रसीद महाशिवे अचला भवीत्या स्थिराभव मद्गृहे यावत् तिष्ठन्ति वेदाश्च यावच्चन्द्र यावद्विष्णुश्च यावत् तावत् कुरु कृपा मयि चान्द्रीकला यथा शुक्ले वर्धते सा दिने दिने तथा दयाते मय्येव वर्धतामभिवर्धताम् यथा वैकुण्ठ नगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरम् श्रीविष्णुना सख Bye. योगिनां हृदये नित्यं यथा तिष्ठसि विष्णुना तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह नारायणस्य हृदये भवति यतास्ते नारायणोऽपि तव हृत्कमले यथास्ते नारायणस्त्वमपि नित्यमुभौ तथैव तौ तिष्ठतां कृति ममापि दयान्वितौ श्री विज्ञानवृद्धिं हृदये कुरु श्री सौभाग्यवृद्धिं कुरु मे गृहे श्री दया सुवृद्धिं कुरुतां मयि कुरु श्री सुवर्णवृद्धिं कुरु मे गृहे श्री न त्यजेता श्रितकल्पवल्ली सद्भक्तचिन्तामणिकामधेनो विश्वस्य मातर्भव सुप्रसन्ना गृहे कलत्रेषु च पुत्रवर्गे आद्यादिमाये त्वमजाण्डबीजम् त्वमेव साकारनिराकृतिस्त्वं त्वया धृताश्चाब्ज भवाण्ड सङ्गाश्चित्रम् चरित्रम् तव देवि विष्णोः ब्रह्मरुद्रादयो रुद्रादयो देवा वेदाशापि न शक्नुयुः महिमानं तव स्तोतुं मन्दोकं शक्नुयां कथम् अम्बत्वदस्सवाक्यानि सूक्ता सूक्तानि यानि च तानि स्वीकुरु सर्वज्ञे दयालुत्वेन सादरं भवतीं शरणं गत्वा कृतार्था स्युः पुरातना इति सञ्चिन्त्य मनसा त्वामखं शरणं व्रजे अनन्ता अनन्तानित्यसुखिनत्वद्भक्ता त्परायणाः इति वेदप्रमाणादि देवि त्वां शरणं व्रजे तव प्रतिज्ञा मद्भक्ता न नश्यन्तीत्यपि क्वचित् इति सञ्चित्य सञ्चित्य प्राणान् सन्धारयाम्यहम् त्वदीनस्त्वहं मातस्त्वत्कृपा मयि विद्यते यावत् सम्पूर्णकामस्या तावद्देहि दयानि दे क्षणमात्रन्न शक्नोमि जीवितं त्वत्कृपां विना न जीवन्तीह जलजा जलं त्यक्त्वा जलग्रहा यथा हि पुत्रवात्सल्या जननि प्रस्नुतस्तनि वत्सं त्वरितमागत्य सम्प्रीणयति वत्सला यदि स्याम् तव पुत्रोकं माता त्वं यदि मामकी दयापयोदरस्तन्यसुधाभिरभिषिञ्च माम् मृग्यो मयि दौषैकमन्दिरे पांसूनाम् वृष्टिबिन्दूनाम् दोषाणाञ्चन मे मतिः पापिनामहमेवाज्ञो दयालूनां त्वमग्रिणे दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये विधिनाहं न सृष्ट्ये चेन्न स्यात्तव दयालुता आमयो वा न सृष्टे दौषधस्य वृतोदयः कृपा मदग्रजा किं ते अहं किं वा तदग्रजः विचार्या देहि मे वित्तं तव देवि दयानि मातापितात्वं दे। नातापिता त्वं गुरुसद्गतिश्री मेव सज्जीवनहेतुभूता अन्यं न मन्ये जगदेकनाथे त्वमेक सर्वं मम देवि सत्ये आद्यादिलक्ष्मीर्भवसुप्रसन्ना विशुद्धविज्ञानसुखैकदोग्री अज्ञानहन्त्री त्रिगुणातिरिक्ता प्रज्ञाननेत्री भव सुप्रसन्ना अशेष वाग्जाड्यमलापहन्त्री नवं नवं स्पष्ट सुवाक्प्रदायिनी ममेह जिह्वाग्रसुरङ्गनर्तकी भव प्रसन्ना वदने च मे श्री समस्त सम्पत्सु विराजमाना समस्त तेजश्चय भासमाणा विष्णुप्रिये त्वं भवदीप्यमाणा वाग्देवता मे नयने प्रसन्ना सर्वप्रदर्शे सकलार्तदे त्वं प्रभासु दया प्रदोग् त्वं सुमुखी भव श्री हिरण् प्रसन्ना सर्वार्थदा सर्व सर्वेश्वरी सर्वत्री सर्वोन्नता त्वम् सुमुखी भव श्रीर् मे नयने प्रसन्ना समस्तविघ्नौघविनाशकारिणि समस्त भक्तो विचक्षणा अनन्त हिरण्मयी मे नयने प्रसन्ना देवि प्रसीद दयनीयतमाय मह्यम् देवादिनाथ भव देवगणाभिवन्द्ये मातस्तथैव भव सन्निहिता दृशोर्मि पत्या समं मम मुखे भव सुप्रसन्ना मावत्स भैरभयदानकरोऽर्पितस्ते मौलौ ममेति मयि दीनदयानुकम्पे मातः समर्पय मुदा करुणाकटाक्षम् माङ्गल्यबीजमिह न सृज जन्म मातः कटाक्षैः का कामदुक्तवानस्तु चिन्ता मणिः करः सुरतरुः सदा भवे तव दया रसो मम रसायनं चान्वकम् मुखं तव कलानिधिर्विविध वाञ्छितार्थप्रदम् यथा रसस्पर्शनतो यसोऽपि सुवर्णता स्यात्कमले तथा ते कटाक्षसंस्पर्शनतो जनानाम् मङ्गलानामपि मङ्गलत्वम् देहीति नास्तीति वचः प्रवेशात् भीतो रमे शरणं प्रपद्ये अतः सदास्मिन् अभयप्रदा त्वं सहैव पत्या मयि सन्निदेहि कल्पद्रुमेण मणिना सहिता सुरम्या श्रीस्त्रीकलामयि रसेन रसायनेन आस्तां यतो मम शिरःकरदृष्टिपाद स्पृष्टा सुवर्णवपुषः स्थिरजङ्मा स्युः आद्यादिविष्णो स्थिरधर्मपत्नी त्वमेव पत्या मयि सन्निदेहि आद्यादिलक्ष्मि त्वदनुग्रहेण पदे पदे निधि दर्शनम् स्यात् आद्यादिलक्ष्मी हृदयम् पठेद्य स राज्य तनोति महादरिद्रोऽपि भवेद् नाड्यस्तदन्वये प्रयाति यस्य स्मरणमात्रेण तुष्टा स्याद्विष्णुवल्लभा तस्याभीष्टम् तदत्याश्रुतं पालयति पुत्रवत् इदं रहस्यम् हृदयम् सर्वकामफलप्रदम् जबः पञ्चसहस्रम् तु पुरश्चरणमुच्यते त्रिकालमेककालम् वा नरो भक्तिसमन्वितः यः पटे शृणुयाद्वापि सयाति परमां श्रियम् महालक्ष्मीम् समुद्दिश्य निशिभार्गववासरे श्रीहृदयं जत्वा पञ्चवारं दणी भवेत् अनेन हृदयेनान्नं गर्भिण्या अभिमन्त्रितं ददाति तत्कुले पुत्रो जायते श्रीपतिस्वयं नरेण वातवा न्यालक्ष्मीहृदयमन्त्रिते जले पीते च तद्वंशे मन्तभाग्यो न जायते याश्विने मासि च शुक्लपक्षे रमोत्सवे सन्निहिते सुभक्त्या पटेत तैकोतरवारवृद्ध्य लभेत्स सौवर्णमयीम् सुवृष्टिम् ययेक भक्तोऽन्वखमेकवर्षम् विशुद्धति सप्ततिवारजापि समन्द भाग्योऽपि रमाकटाक्षात् भवेत् सहस्राक्ष शताधिक श्री श्रीशाङ्ग्रि भक्तिम् हरिदास दास्यम् प्रसन्नमन्त्रात् दृढैकनिष्ठाम् गुरुस्मृतिम् निर्मल बोध बुद्धिम् प्रदेहि मातः परमम् पदम् श्री पृथ्वीपतित्वम् पुरुषोत्तमत्वम् विभूतिवासं विविदार्थसिद्धिम् सम्पूर्णकीर्तिं बहु वर्षभोगम् प्रदेहि मे लक्ष्मि पुनः पुनस्त्वम् वादार्थसिद्धिम् बहुलोकवश्यम् वयस्थिरत्वं ललनासु भोगम् पौत्रादिलब्धिम् सकलार्थसिद्धिम् प्रदेहि मे भार्गविजन्म जन्मणि सुवर्णवृद्धिं कुरु मे गृहे श्री सुदान्यवृद्धिं कुरु मे गृहे श्री कल्याण वृद्धिं कुरु मे गृहे श्री विभूतिवृद्धिं कुरु मे गृहे श्री ध्यायेल्लक्ष्मीं प्रकसितमुखीं कोटिबालार्कबासाम् विदुत्वर्णाम्बरवरदराम् भूषनाड्यां सुशोभाम् बीजापूरं सरसिजयुगम् बिभ्रतीं स्वर्णपात्रं भर्त्रायुक्ताम् मुहुरभयदां मह्यमप्यच्युत श्री गुह्यातिगुह्य गोत्री त्वम् गृहाणास्मत्कृतम् जपम् सिद्धिर्भवतु मे देवि त्वत्प्रसादान्मयि स्थिता इति श्री अथर्वणरहस्ये श्रीलक्ष्मीहृदयस्तोत्रम् सम्पूर्णम् श्रीगुरुभ्यो नमः हरिः ओम्